श्री स्वामी समर्थ. दीपावलीच्या काळामध्ये आपल्याला आपल्या घरातील अलक्ष्मी निस्सारण होण्यासाठी आणि घरामध्ये लक्ष्मी स्थिर होण्यासाठी विशेष प्रकारची सेवा करायची आहे. दिनांक 24 ऑक्टोबर ते 31 ऑक्टोबर म्हणजे अष्टमी ते अमावस्या या काळामध्ये आपल्याला ही सेवा करायची आहे. त्यामध्ये आपल्याला जे दीपावली संच आहे आपल्याकडं, त्यामधील यज्ञभूमीतील जी रक्षा आहे ती आणि पांढरी मोहरी हे आपल्याला थोडी थोडी हातात घ्यायची आहे आणि मोठ बंद करून त्यावरती 11 वेळेस वल्गा सुक्त, 11 वेळेस काल भैरवाष्टक आणि 1 माळ श्री स्वामी समर्थ मंत्र जप म्हणायचा आहे. आणि हे झाल्यानंतर ती रक्षा आणि ती मोहरी आपल्या घरामध्ये सर्व ठिकाणी चौफेर टाकायची आहे. या सेवेमुळे आपल्या घरातील जे अलक्ष्मी असते आणि वाईट शक्ती ज्या असतात ते निघून जातात आणि घरामध्ये लक्ष्मी स्थिर होत असते. श्री स्वामी समर्थ. अथर्ववेदोक्तवल्गा सुक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मासे कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्कवाकावजेवा यां गृहिण्याव्यां ते कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुरेकशपे पशूनाम् उभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्गार्हपत्ते पूर्वाग्नाव तदुष्यथा शालायां कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रति हरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दभ कृत्यम्यं चक्रुः पुनः प्रति हरामितां यां ते कृत्यं कृपे वददुष्मशाणे वानिश्रकणो सद्दने कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुपुरुषास्ते आग्नं संघसुकेसि यां रोगं निर्दाहं क्रव्यादं पुनः प्रति हरामिताम् अपदेनाज वारेणातां पतेत् प्रहिम्नसि आदिरमर्याधीरभ्यः सन्धवा राच्यत्या यष्टकारणशशाक कर्तुं शत्रपादमङ्गुरिं चकारभद्रमस्मभ्यं भगो भमग्वद्दभ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तमहन्तुमतावदिनाग्निर्विद्यत्वस्तया. अथर्ववेदोक्तवल्गा सुक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मासे कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्कवाकावजेवा यां गृहिण्याव्यां ते कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुरेकशपे पशूनाम् उभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्गार्हपत्ते पूर्वाग्नाव तदुष्यथा शालायां कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रति हरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दभ कृत्यम्यं चक्रुः पुनः प्रति हरामितां यां ते कृत्यं कृपे वददुष्मशाणे वानिश्रकणो सद्दने कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुपुरुषास्ते आग्नं संघसुकेसि यां रोगं निर्दाहं क्रव्यादं पुनः प्रति हरामिताम् अपदेनाज वारेणातां पतेत् प्रहिम्नसि आदिरमर्याधीरभ्यः सन्धवा राच्यत्या यष्टकारणशशाक कर्तुं शत्रपादमङ्गुरिं चकारभद्रमस्मभ्यं भगो भमग्वद्दभ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तमहन्तुमतावदिनाग्निर्विद्यत्वस्तया. अथर्ववेदोक्तवल्गा सुक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मासे कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्कवाकावजेवा यां गृहिण्याव्यां ते कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुरेकशपे पशूनाम् उभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्गार्हपत्ते पूर्वाग्नाव तदुष्यथा शालायां कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रति हरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दभ कृत्यम्यं चक्रुः पुनः प्रति हरामितां यां ते कृत्यं कृपे वददुष्मशाणे वानिश्रकणो सद्दने कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुपुरुषास्ते आग्नं संघसुकेसि यां रोगं निर्दाहं क्रव्यादं पुनः प्रति हरामिताम् अपदेनाज वारेणातां पतेत् प्रहिम्नसि आदिरमर्याधीरभ्यः सन्धवा राच्यत्या यष्टकारणशशाक कर्तुं शत्रपादमङ्गुरिं चकारभद्रमस्मभ्यं भगो भमग्वद्दभ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तमहन्तुमतावदिनाग्निर्विद्यत्वस्तया. अथर्ववेदोक्तवल्गा सुक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मासे कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्कवाकावजेवा यां गृहिण्याव्यां ते कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुरेकशपे पशूनाम् उभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुर्गार्हपत्ते पूर्वाग्नाव तदुष्यथा शालायां कृत्यम्यं चक्रुः पुनः प्रति हरामिताम् यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रति हरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दभ कृत्यम्यं चक्रुः पुनः प्रति हरामितां यां ते कृत्यं कृपे वददुष्मशाणे वानिश्रकणो सद्दने कृत्यम्यं चक्रुः पुनः प्रति हरामिताम्
यां ते चक्रुपुरुषास्ते अग्नं सङ्गसुखेसि यां रोगं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अपदेनाजुभारेण तां पतित्प्रहिम्नसि अदिरोमर्याधीरभ्यासन्दवा राच्यत्या यश्चकारणशशाकर्तुं शत्रपादमङ्गुरिं चकारपत्रमस्मभ्यं भगो भमग्वद्भ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तं हन्तुमतावदिनाग्निर्विद्यत्वस्तया अथर्ववेदोक्तवल्गा सुक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्यामे मासे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुकृकवाकावजेवा यां कृणीयाव्यां ते कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुरेकशपे पशूनामुभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावतुदुष्टिधा शालायां कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते कृत्यं कुपेवधूष्मशाणे वानिश्रकणुः सद्दने कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुपुरुषास्ते अग्नं सङ्गसुखेसि यां रोगं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अपदेनाजुभारेण तां पतित्प्रहिम्नसि अदिरोमर्याधीरभ्यासन्दवा राच्यत्या यश्चकारणशशाकर्तुं शत्रपादमङ्गुरिं चकारपत्रमस्मभ्यं भगो भमग्वद्भ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तं हन्तुमतावदिनाग्निर्विद्यत्वस्तया अथर्ववेदोक्तवल्गा सुक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्यामे मासे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुकृकवाकावजेवा यां कृणीयाव्यां ते कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुरेकशपे पशूनामुभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावतुदुष्टिधा शालायां कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते कृत्यं कुपेवधूष्मशाणे वानिश्रकणुः सद्दने कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुपुरुषास्ते अग्नं सङ्गसुखेसि यां रोगं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अपदेनाजुभारेण तां पतित्प्रहिम्नसि अदिरोमर्याधीरभ्यासन्दवा राच्यत्या यश्चकारणशशाकर्तुं शत्रपादमङ्गुरिं चकारपत्रमस्मभ्यं भगो भमग्वद्भ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तं हन्तुमतावदिनाग्निर्विद्यत्वस्तया अथर्ववेदोक्तवल्गा सुक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्यामे मासे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुकृकवाकावजेवा यां कृणीयाव्यां ते कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुरेकशपे पशूनामुभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावतुदुष्टिधा शालायां कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते कृत्यं कुपेवधूष्मशाणे वानिश्रकणुः सद्दने कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुपुरुषास्ते अग्नं सङ्गसुखेसि यां रोगं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अपदेनाजुभारेण तां पतित्प्रहिम्नसि अदिरोमर्याधीरभ्यासन्दवा राच्यत्या यश्चकारणशशाकर्तुं शत्रपादमङ्गुरिं चकारपत्रमस्मभ्यं भगो भमग्वद्भ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तं हन्तुमतावदिनाग्निर्विद्यत्वस्तया अथर्ववेदोक्तवल्गा सुक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्यामे मासे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुकृकवाकावजेवा यां कृणीयाव्यां ते कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुरेकशपे पशूनामुभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावतुदुष्टिधा शालायां कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते कृत्यं कुपेवधूष्मशाणे वानिश्रकणुः सद्दने कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुपुरुषास्ते अग्नं सङ्गसुखेसि यां रोगं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अपदेनाजुभारेण तां पतित्प्रहिम्नसि अदिरोमर्याधीरभ्यासन्दवा राच्यत्या यश्चकारणशशाकर्तुं शत्रपादमङ्गुरिं चकारपत्रमस्मभ्यं भगो भमग्वद्भ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तं हन्तुमतावदिनाग्निर्विद्यत्वस्तया अथर्ववेदोक्तवल्गा सुक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्यामे मासे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुकृकवाकावजेवा यां कृणीयाव्यां ते कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुरेकशपे पशूनामुभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम्
यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावतुदुष्टितः शालायां कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभ कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते कृत्यं कृपेवदुश्मशाणे वानिचक्रणुः सद्दने कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुपुरुषास्ते आग्नं सङ्गसुकेसि यां रूपं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अपदेनासभारेण ताम्पतिप्रहिम्नसि अदिरोमर्याधीरभ्यासन्दवा राच्यत्या यश्च कारणशशाकर्तुं शत्रुपादमङ्गुरिं चकारभद्रमस्मभ्यं भगो भमग्वद्दभ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तमहन्तुमतावदिनाग्निर्विद्यत्वस्तया अथर्ववेदोक्तवल्गासूक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मासे कृत्यम्यं चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुकृकवाकावजेवा यां क्रीर्णीयाव्यां ते कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुरेकशपे पशूनाम् उभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावतुदुष्टितः शालायां कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभ कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते कृत्यं कृपेवदुश्मशाणे वानिचक्रणुः सद्दने कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुपुरुषास्ते आग्नं सङ्गसुकेसि यां रूपं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अपदेनासभारेण ताम्पतिप्रहिम्नसि अदिरोमर्याधीरभ्यासन्दवा राच्यत्या यश्च कारणशशाकर्तुं शत्रुपादमङ्गुरिं चकारभद्रमस्मभ्यं भगो भमग्वद्दभ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तमहन्तुमतावदिनाग्निर्विद्यत्वस्तया अथर्ववेदोक्तवल्गासूक्त यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मासे कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुकृकवाकावजेवा यां क्रीर्णीयाव्यां ते कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुरेकशपे पशूनाम् उभयादति कर्दवे कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुर्मूलायां वल्गं वनराज्यं क्षेत्रे ते कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावतुदुष्टितः शालायां कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षुषु कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभ कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते कृत्यं कृपेवदुश्मशाणे वानिचक्रणुः सद्दने कृत्यम्यं चक्रुः पुनः प्रतिहरामितां यां ते चक्रुपुरुषास्ते आग्नं सङ्गसुकेसि यां रूपं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अपदेनासभारेण ताम्पतिप्रहिम्नसि अदिरोमर्याधीरभ्यासन्दवा राच्यत्या यश्च कारणशशाकर्तुं शत्रुपादमङ्गुरिं चकारभद्रमस्मभ्यं भगो भमग्वद्दभ्यः कृत्यं कृतं वल्गिनं मृणं शपत्ययमिन्द्रस्तमहन्तुमतावदिनाग्निर्विद्यत्वस्तया श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनं नृपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूरटङ्कपाशदण्डपाणिमादिकारणं शामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुचर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाविरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पणाशनं करालदं श्रमक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मचण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्गणायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गगोविन्दं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनं नृपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूरटङ्कपाशदण्डपाणिमादिकारणं शामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिं काशिकापुराधिनाथकालभैरवं भजे
धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकम् सुचर्मदायकम् विभुम् स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवम् भजे रत्नपादुकाप्रभाविरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतम् निरञ्जनम् मृत्युदर्पणाशनम् करालदम् श्रमक्षणम् काशिकापुराधिनाथ कालभैरवम् भजे अट्टहासभिन्नपद्मचण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकम् कपालमालिकन्दरम् काशिकापुराधिनाथ कालभैरवम् भजे भूतसङ्गणायकम् विशालकीर्तिदायकम् काशिवासलोकपुण्यपापशोधकम् विभुम् नीतिमार्गगोविन्दम् पुरातनम् जगत्पतिम् काशिकापुराधिनाथ कालभैरवम् भजे श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनं कृपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूरटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकम् सुचर्मदायकम् विभुम् स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवम् भजे रत्नपादुकाप्रभाविरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतम् निरञ्जनम् मृत्युदर्पणाशनम् करालदम् श्रमक्षणम् काशिकापुराधिनाथ कालभैरवम् भजे अट्टहासभिन्नपद्मचण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकम् कपालमालिकन्दरम् काशिकापुराधिनाथ कालभैरवम् भजे भूतसङ्गणायकम् विशालकीर्तिदायकम् काशिवासलोकपुण्यपापशोधकम् विभुम् नीतिमार्गगोविन्दम् पुरातनम् जगत्पतिम् काशिकापुराधिनाथ कालभैरवम् भजे श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनं कृपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूरटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकम् सुचर्मदायकम् विभुम् स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाविरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतम् निरञ्जनम् मृत्युदर्पणाशनम् करालदम् श्रमक्षणम् काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मचण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकम् कपालमालिकन्दरम् काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्गणायकम् विशालकीर्तिदायकम् काशिवासलोकपुण्यपापशोधकम् विभुम् नीतिमार्गगोविन्दम् पुरातनम् जगत्पतिम् काशिकापुराधिनाथ कालभैरवं भजे श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनं कृपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे शूरटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकम् सुचर्मदायकम् विभुम् स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुकाप्रभाविरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतम् निरञ्जनम् मृत्युदर्पणाशनम् करालदम् श्रमक्षणम् काशिकापुराधिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मचण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकम् कपालमालिकन्दरम् काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्गणायकम् विशालकीर्तिदायकम् काशिवासलोकपुण्यपापशोधकम् विभुम् नीतिमार्गगोविन्दम् पुरातनम् जगत्पतिम् काशिकापुराधिनाथ कालभैरवं भजे
श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनं कृपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिं काशिकापुराधिनाथकालभैरवं भजे। धर्मसेतुपालकं अधर्ममार्गनाशकं कर्मपाशमोचकं सुचर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे। रत्नपादुकाप्रभाविरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पणाशनं करालदं श्रमक्षणं काशिकापुराधिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मचण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुराधिनाथकालभैरवं भजे। भूतसङ्गणायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गगोविन्दं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे। श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनं कृपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिं काशिकापुराधिनाथकालभैरवं भजे। धर्मसेतुपालकं अधर्ममार्गनाशकं कर्मपाशमोचकं सुचर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे। रत्नपादुकाप्रभाविरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पणाशनं करालदं श्रमक्षणं काशिकापुराधिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मचण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुराधिनाथकालभैरवं भजे। भूतसङ्गणायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गगोविन्दं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे। श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनं कृपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिं काशिकापुराधिनाथकालभैरवं भजे। धर्मसेतुपालकं अधर्ममार्गनाशकं कर्मपाशमोचकं सुचर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे। रत्नपादुकाप्रभाविरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पणाशनं करालदं श्रमक्षणं काशिकापुराधिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मचण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुराधिनाथकालभैरवं भजे। भूतसङ्गणायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गगोविन्दं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे। श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनं कृपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुराधिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिं काशिकापुराधिनाथकालभैरवं भजे।
धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकम् सुचर्मदायकम् विभुम् स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथकालभैरवम् भजे रत्नपादुकाप्रभाविरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतम् निरञ्जनम् मृत्युदर्पणाशनम् करालदम् श्रमक्षणम् काशिकापुराधिनाथकालभैरवम् भजे अट्टहासभिन्नपद्मचण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकम् कपालमालिकन्दरम् काशिकापुराधिनाथकालभैरवम् भजे भूतसङ्गणायकम् विशालकीर्तिदायकम् काशीवासलोकपुण्यपापशोधकम् विभुम् नीतिमार्गगोविन्दम् पुरातनम् जगत्पतिम् काशिकापुराधिनाथकालभैरवम् भजे श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनङ्घ्रिपङ्कजम् व्यालयज्ञसूत्रमिन्दुशेखरम् कृपाकरम् नारदादियोगिवृन्दवन्दितम् दिगम्बरम् काशिकापुराधिनाथकालभैरवम् भजे भानुकोटिभास्वरम् भवब्धितारकम् परम् नीलकण्ठमीप्सितार्थदायकम् त्रिलोचनम् कालकालमम्बुजक्षमक्षशूलमक्षरम् काशिकापुराधिनाथकालभैरवम् भजे शूलटङ्कपाशदण्डपाणिमादिकारणम् शामकायमादिदेवमक्षरम् निरामयम् भीमविक्रमम् प्रभुम् विचित्रताण्डवम् प्रियम् काशिकापुराधिनाथकालभैरवम् भजे भुक्तिमुक्तिदायकम् प्रशस्तचारुविग्रहम् भक्तवत्सलम् स्थितम् समस्तलोकविग्रहम् विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिम् काशिकापुराधिनाथकालभैरवम् भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकम् सुचर्मदायकम् विभुम् स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथकालभैरवम् भजे रत्नपादुकाप्रभाविरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतम् निरञ्जनम् मृत्युदर्पणाशनम् करालदम् श्रमक्षणम् काशिकापुराधिनाथकालभैरवम् भजे अट्टहासभिन्नपद्मचण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकम् कपालमालिकन्दरम् काशिकापुराधिनाथकालभैरवम् भजे भूतसङ्गणायकम् विशालकीर्तिदायकम् काशीवासलोकपुण्यपापशोधकम् विभुम् नीतिमार्गगोविन्दम् पुरातनम् जगत्पतिम् काशिकापुराधिनाथकालभैरवम् भजे श्रीगणेशाय नमः। ॐ देवराजसेव्यमानपावनङ्घ्रिपङ्कजम् व्यालयज्ञसूत्रमिन्दुशेखरम् कृपाकरम् नारदादियोगिवृन्दवन्दितम् दिगम्बरम् काशिकापुराधिनाथकालभैरवम् भजे भानुकोटिभास्वरम् भवब्धितारकम् परम् नीलकण्ठमीप्सितार्थदायकम् त्रिलोचनम् कालकालमम्बुजक्षमक्षशूलमक्षरम् काशिकापुराधिनाथकालभैरवम् भजे शूलटङ्कपाशदण्डपाणिमादिकारणम् शामकायमादिदेवमक्षरम् निरामयम् भीमविक्रमम् प्रभुम् विचित्रताण्डवम् प्रियम् काशिकापुराधिनाथकालभैरवम् भजे भुक्तिमुक्तिदायकम् प्रशस्तचारुविग्रहम् भक्तवत्सलम् स्थितम् समस्तलोकविग्रहम् विनीक्वनन्मनोज्ञहेमकिन्किनिल्लसत्कटिम् काशिकापुराधिनाथकालभैरवम् भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकम् सुचर्मदायकम् विभुम् स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथकालभैरवम् भजे रत्नपादुकाप्रभाविरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतम् निरञ्जनम् मृत्युदर्पणाशनम् करालदम् श्रमक्षणम् काशिकापुराधिनाथकालभैरवम् भजे अट्टहासभिन्नपद्मचण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकम् कपालमालिकन्दरम् काशिकापुराधिनाथकालभैरवम् भजे भूतसङ्गणायकम् विशालकीर्तिदायकम् काशीवासलोकपुण्यपापशोधकम् विभुम् नीतिमार्गगोविन्दम् पुरातनम् जगत्पतिम् काशिकापुराधिनाथकालभैरवम् भजे कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधनम् विचित्रपुण्यवर्धनम् शोकमोहदैन्यलोभकोपतापनाशनम् ते प्रयन्ति कालभैरवङ्घ्रिसन्निधिम् ध्रुवम् श्रीमत्शङ्कराचार्य विरचितम् कालभैरवाष्टकस्तोत्रम्। श्री स्वामी समर्थ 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 श्री स्वामी समर्थ
श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ श्री स्वामी समर्थ महाराज की जय।